सर्वत्र भाषाणाम् एकताया रक्षणापि केवलं संस्कृते नैव क्रियमाणम् अस्ति। अस्यां भाषायां केवलं आर्यावर्तस्य अपि तु निखिलस्यापि जगतः मानवानां कृते हितसाधकाः जीवनोपयोगिनः सिद्धान्ताः प्रतिष्ठापिताः सन्ति। इयमेव सा भाषा यत्र ध्वनि लिपेश्च सर्वत्रैकरूपता वर्तते। संस्कृतभाषायाम् अल्पाक्षरैः अत्यंत गांभीर्य गहनार्थ युक्तानि तादृश ध्येयवाक्यानि गुरु इव मित्र इव श्रेयो भिलाष इव अस्माकं निरन्तरं प्रेरयन्ति। अत्र उक्तम् अस्ति एक प्रसिद्ध श्लोकमाध्यमेण, अंगान बंगान कलिंगान असम मणिपुरान कोसलान केरलादीन पंचाम्बु द्राविडाख्या मुदयपुरमः राष्ट्रविंध्य प्रदेशां वदनन्त्येकत्व सूत्रे बहुमत जनतां भारतीयां विकीर्णां पूष्णन्ति मानवत्वं जगति विजयति भारतीर निर्जराणां भारतीर निर्जरा निर्जराणां। एवं प्रकारेण संस्कृत भाषया सर्वविध मानुष एकीक्रियते। अयं संस्कृत भाषा संपूर्ण मानवानां कृते अतीव उपयोगी अस्ति इति तथा च मम पूर्ववक्ताभिः कथितं यत् संस्कृतभाषा तत्र सङ्गणककृते आईटी इत्यस्य कृतेपि अतीव महत्वपूर्णा विद्यते। अयं तत्र आईटी कंप्यूटर मध्ये मोबाइल मध्ये इत्यादि मध्येपि सम्यक्तया कार्यं कर्तुं शक्नोति। तथा च अद्य भवद्भिः अत्र लिटिल गुरु इति माध्यमेन यत् महनीय कार्यं कृतं तेन सर्वेभ्यः संस्कृत छात्रेभ्यः अतीव उपकार भविष्यति इति ममापि कामना वर्तते। तथा च अद्य अयं परम पवित्र दिने भवद्भिः मया अत्र अवसरं दत्तं, तस्य कृते भवद्भिः धन्यवाद पात्राः सन्ति। अन्ते च सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। धन्यवादः।